मौक्तिकानां माला क्लिप्तासनस्थस्फटिकमणिनिभै मौक्तिके मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरपरवरचतै मुक्तिपीयूषवर्षैः आनन्दीनः पुनीयात् अर्नलिनगदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्यविरदरसुरनिलश्चन्द्रसूर्योश्च नैत्रै करुणावाशा शिशिररौद्रौ मुखमपि दहनो यस्य वास्तैयं मद्भिः अन्तस्थयं यस्य विश्वं सुरनरखगभौगिगन्धर्वदैत्यै चित्रं रं रम्यते तमत्रिभुवनवपुंसं विष्णुमिञ्चं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपितवस्त्रं सरसिंहरुहेक्षणं सहारवक्षस्थलशौभिकौस्तुभं नमामि विष्णुं सरसा चतुर्भुजं। हरि ओम्।